समयेन स्मृतवान्। अस्तु। एवं तर्हि गते पाठे स्तम्भशकृतोरिन् इति सूत्रं पठितं। स्तम्भे उपपदे शकृत् इति उपपदे च धातोः इन् प्रत्ययः भवति। तत्र स्तम्भकरिर्वत् व्रीहिः शकृत्करिर्वत्सः इति उदाहरणद्वयं साधितम्। ततः परं व्रीहिवत्सयोः इति किम्? तत्र व्रीह्यर्थः वत्सार्थः च यदा न भवति तदा तु स्तम्भकारः शकृतकारः इति अ, अणप्रत्ययः एव भवति। तदनन्तरम् अस्माभिः हरतेर्धृतिनाथयोः पशौ इति सूत्रं पठितम्। धृतिनाथयोः उपपदयोः ह्रियः इन् स्यात्। नाम ह्रिय इति धातोः तत्र इन् इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। पशौ कर्तरि नाम कर्ता यदा तत्र पशुः गम्यमानः भवति तदा। ततः धृतिं हरति इति धृतिहरिः नाथम् अर्थात् नासारज्जुं हरति यः सः नाथहरिः भवति। पश्वर्थः यदा न भवति तदा तु तत्र एषः इन् प्रत्ययः न भवति। तदा तु क्रियो हेतुताच्छील्यान् लोमेषु इत्यनेन अ, अ, न न तत्र तु अणप्रत्ययः एव भवति। अतः धृतिहारः नाथहारः एवं रूपं भवति। वस्तुतः गते पाठे अत्र मया किमुक्तमासीत् नाम हरः इत्यत्र अच् न सम्भवति नाम पाठभेदः अस्ति। अन्यत्र धृतिहारः नाथहारः इति दृश्यते। काशिकायामपि पाठः अस्माभिः दृष्टः। वस्तुतः कौमुद्यामपि पाठभेदः दृष्टः अस्माभिः। कौमुद्यामपि अन्यत्र पाठः धृतिहारः नाथहारः इति दृश्यते। तथा चेत् प्रकृते तु तत्र धृतिहरः नाथहरः इति खलु पाठः दृश्यते। इति चेत् प्रयोगस्य तस्यापि यद्यपि सङ्गतिः भवितुमर्हति। धृतेः हरः धृतिहरः हरति इति हरः धृतेः हरः धृतिहरः नाथस्य हरः नाथहरः एवं विग्रहेण यद्यपि एतद् रूपद्वयमपि साधयितुं शक्यते परन्तु प्रकृते षष्ठी तत्पुरुषसमासप्रसङ्गः नास्ति खलु। प्रकृते तु पश्वर्थे गम्यमाने इन् प्रत्ययः भवति। पश्वर्थः यदि नास्ति तर्हि तु अन्यः प्रत्ययः भवति। सः कः सः अण् इत्येव भवति इति तत्र अस्माभिः अवगन्तव्यं भवति। अतः वस्तुतः यः पाठः अत्र धृतिहारः इति रूपेण अथवा नाथहारः इति रूपेण दृश्यमानः अस्ति सः पाठः एव वस्तुतः अत्र अस्माभिः अङ्गीकरणीयः। एवमत्र समन्वयनं द्रष्टव्यम्। अस्तु। तदनन्तरम् अस्माभिः फले ग्रहिरात्मं भरिश्च इति सूत्रं पठितम्। अत्र इन् प्रत्ययान्तं शब्दद्वयं निपातितं फले ग्रहिः आत्मं भरिः इति च। तर्हि तत्र फलानि गृह्णाति फले ग्रहिः इति साधितम्। ततः च अत्र किं किं निपातितम् इत्यपि उक्तम्। उपपदस्य एदन्तत्वं ग्रहेः इन् प्रत्ययश्च निपात्यते इति तत्र उक्तमासीत्। पुनः आत्मानं बिभर्ति आत्मं भरिः। अत्र आत्मा आत्मन् शब्दस्य मुमागमः अपि निपात्यते इत्युक्तम्। ततः भृञः इन् प्रत्ययः तत्र भवति। ततः चात् कुक्षिं भरिः नाम फले गृहीरात्मं भरिश्च इत्यत्र च इति ग्रहणसामर्थ्यात् भृधातोः अपि तत्र इन् प्रत्यये सति कुक्षि इति उपपदे सति भृधातोः कुक्षिं भरिः इति रूपं सिद्धं भवति। ततः तत्र किञ्चित् अन्यविधः अपि
अत्र विषयः उक्तः यत् चान्द्रास्तु आत्मोदरकुक्षिष्विति पेठुः। नाम ये चान्द्राः सन्ति ते तु एतेषु आत्मन् उदरकुक्षि इति एतेषु एतेषु सत्सु अपि तत्र एवं पाठं पठितवन्तः इति नाम सूत्रं कृतवन्तः। तस्मात् ते तत्र ज्योत्सनाकरम् उदरं भरयः ज्योत्सनाकरं ज्योत्सनाकरम्भम् उदरं भरयश्चकोराः इति मुरारिप्रयोगः अपि तैः साध्यते। अतः उदरं भरयः इत्यत्र उदरं भरि इति प्रयोगस्यापि ते सिद्धिं कुर्वन्ति। समीचीनं। वंशी महोदय, श्रूयते वा? हरि ओं वंशी आम् महोदय। आम् आम् श्रूयते श्रूयते, क्षम्यतां म्यूट् मध्ये नास्मि मम। चिन्ता नास्ति ततः तत्र हा उदरं भरिः इति अपि प्रयोगः सिद्ध्यति इति तत्र अस्माभिः पठितम्। एतावान् विषयः गते 35 पाठे प्रवृत्तः। इदानीम् अस्माकं क्रमे वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य 36 पाठः आरब्धः भवति। अग्रिमं सूत्रं वयम् अधुना पठामः। तत्र सूत्रम् अग्रे भवति एजेः खश् इति। गतसूत्रं किमासीत्? फले ग्रहिरात्मं भरिश्च इति। एतत्तु षड्विंशं सूत्रमस्ति। ततः एषः अष्टाविंशं सूत्रम् अत्र कथयन्नस्ति। एकक्षणम्। अष्टाध्यायी सूत्रपाठः एजेः खश् इति अस्ति खलु। तर्हि वेदविषयकं सूत्रमस्ति मध्ये। छन्दसि वनसनरक्षिमथाम्। इतः पूर्वम् अस्माभिः अत्र पश्यन्तः सन्ति खलु। इतः पूर्वम् अस्माभिः षड्विंशं सूत्रं पठितं फले ग्रहिरात्मं भरेश्च। मध्ये छन्दसि अर्थात् वेदे एषः विषयः भवति। वेदविषयकः एषः विषयः भवति। अतः एतत् सूत्रं किं सूत्रं? छन्दसि वनसनरक्षिमथाम् इति सूत्रं वैदिके प्रकरणे एव तत्र व्याख्यास्यते। अतः तत् वैदिकं सूत्रं विहाय अग्रे गतवान् एजेः खश् इति सूत्रम् इदानीम् आरब्धं वर्तते। अस्तु पश्यामः। तर्हि तत्र पदच्छेदम् आदौ वयं पश्यामः। एजेः इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। एकक्षणम्। एजेः इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। खश् इति प्रथमा विभक्तेः एकवचनान्तं रूपं भवति। कर्मण्यनित्यतः कर्मणि इति अनुवर्तते। अपि च धातोः प्रत्ययः परश्च एते अधिकाराः अत्र लभ्यन्ते, नाम सम्बध्यन्ते। सूत्रस्य अर्थं पश्यन्तु। अत्र ण्यन्तात् एजेः खश् स्यात्। एकः धातुः अस्ति एजृ कम्पने। कः धातुः अस्ति? एजृ कम्पने इति। तस्य एज् इति अवशिष्यते। ऋ इति वर्णः यः तस्मिन् अस्ति तस्य तु उपदेशे जननासिक् इति तेन संज्ञा भवति। एज् इति अवशिष्यते। ततः एजधातोः प्रेरणार्थे हेतुमति च इत्यनेन णिच् प्रत्ययः भवति। णिचः इ अवशिष्यते। एज इ एजि। सम्यक्। एजि इत्यस्य णिजन्तस्य पञ्चमी विभक्तेः एकवचनमस्ति इदं पदम् एजेः इति। अत एव अयमर्थः लभ्यते। पश्यन्तु। ण्यन्तात् एजेः खश् स्यात्। नाम णिजन्तः अस्ति यः एज धातुः एजि इति रूपेण श्रूयमाणः, तस्मात् खश् इति प्रत्ययः भवति इति। समीचीनम्। कस्मिन् अर्थे एषः खश्? कर्तृर्थे। कुतः? कर्तृकृत्
इति पूर्वम् उक्तत्वात्। अतः तर्हि का स्थितिः जायते, रूपं लक्ष्यमस्ति अस्माकं जनमे जयः इति रूपम् अस्माभिः साधनीयमस्ति। परीक्षितः आसीत् खलु, तस्य परीक्षित राजस्य पुत्रः, परीक्षितस्य पुत्रः जनमे जयः इति प्रसिद्धः इतिहासे जातः। व्युत्पत्तिगतः अर्थः यदि स्वीक्रियते तर्हि अन्यः अपि यः कोऽपि जनमे जयः भवितुम् अर्हति। यदि सः कश्चन यः अस्ति सः जनान् यदि एजयति अथवा जनम् एजयति, एजयति नाम कम्पयति, नाम कम्पनं कारयति। एजृकम्पने इत्युक्तं खलु, कम्पनं च भवन्तः जानीयुः एव। तर्हि प्रकृते खश् यः प्रत्ययः तस्य अ अवशिष्यते, शकारः यः अस्ति तस्य हलन्त्यम् इत्यनेन इतसंज्ञा भवति, किञ्च खकारः यः अस्ति तस्य तत्र लशक्वतद्धिते अतद्धिताः लशकवर्गाः प्रत्ययाद्याः इतसंज्ञाः भवन्ति इति तस्य सूत्रस्य अर्थः खलु। अतः खकारस्य इतसंज्ञा भवति अ अवशिष्यते। सूत्रस्य अर्थः तर्हि यथा उक्तः तदनुसारं का स्थितिः अधुना लब्धा, एजि अ इति स्थितिः लब्धा। सम्यक्। परन्तु इदानीं रूपस्य सिद्धिः आरब्धव्या वस्तुतः। जनमेजय इति साधनीयं चेत् तर्हि अत्र कथं विग्रहः करणीयः, जनम् एजयति इति विग्रहः करणीयः। लौकिकविग्रह, अलौकिकविग्रहः कथं करणीयः, जन अम् एजि एवं। ततः अत्र एजेः खश् इत्यनेन खश् इति प्रत्ययः करणीयः, तस्य अ अवशिष्यते। का स्थितिः जायते, जन अम् एजि अ इति स्थितिः जायते। समीचीनम्। हाँ, लिखन्तः भवन्तु, यदि भवन्तः लिखन्ति स्पष्टता भवति। का स्थितिः जाता, जन अम् एजि अ, अ कस्य अवशिष्टः अस्ति, खश् एतस्य अवशिष्टः अस्ति। ततः प्रकृते तत्र आम् शप् इति प्रत्ययः अपि वक्ष्यते, मूले एव वक्ष्यते, अग्रिमसूत्रस्य पठनवेलायाम् उच्यते। यथा खश् इति षित् अस्ति खलु, अपि च षित्वात् तस्य सार्वधातुकसंज्ञा अपि अस्ति। केन, तिङ्क्षित् सार्वधातुकम्। सार्वधातुकसंज्ञा अस्ति इति कारणतः तत्र कर्तरि शप् इत्यनेन शप् प्रत्ययः अपि भवति। कर्तृर्थे सार्वधातुके परे धातोः शप् प्रत्ययः भवति। अस्य खश् इति प्रत्ययस्य अर्थः कर्ता अस्ति एव, अतः कर्तृर्थः सार्वधातुकप्रत्ययः एषः खश् भवति। अतः एतादृशे सार्वधातुके प्रत्यये यथा भवति इत्यत्र कर्तरि शप् इत्यनेन शपं कुर्मः खलु, तद्वद् अत्रापि शप् भवति, प्राप्तिरस्ति। यद्यपि तद्विनापि रूपं सिद्ध्यति परन्तु तस्य प्राप्तिरस्ति, तस्य अवरोधं कर्तुं न शक्नुमः। एवं खलु। तर्हि का स्थितिः जायते, जन अम् एजि अ अ, एवं स्थितिः जाता खलु। जन अम् एजि अ अ। ततः प्रकृते शपः यः अ, खशः च यः अ, तयोः द्वयोः अकारयोः अतो गुण इत्यनेन पररूपं भवति। सम्यक्। का स्थितिः जायते पुनः, वदन्तु कोऽपि, केऽपि वदन्तु यः लिखन् अस्ति। पररूपानन्तरं का स्थितिः जाता, हरि ओम्, कोऽपि अस्ति अत्र लिखन्, कापि वा, हरिः। जन हाँ अम हाँ एज आ हाँ, जन अम् एजि जी जी एजि अ। एजी आ हम्म, तथा
हा इदानीम् अग्रे प्रकृते सार्वधातुकार्धधातुकयोः इत्यनेन धातोः इकारस्य गुणः भवति, एकारः भवति। का स्थितिः जाता? जना अम् एजे आ इति भवति। जन अम् एजे अ। अधुना अस्य एकारस्य एचोयवायावः इत्यनेन अयादेशः जातः। का स्थितिः जाता? जना अम् आम्, एजय एजय अ। हा, जन अम् एजय अ। हा, अस्तु। इदानीं तत्र एतदस्ति खलु, अम् एतस्य सुबोधातुप्रातिपदिकयोः इत्यनेन लुक् भवति। का स्थितिः जाता? जना एजय इति भवति। जन एजय इति स्थितिः प्राप्ता खलु। जन एजय इति स्थिते अवधानं करणीयम्। एजय इति यत् अस्ति खलु, तस्य अन्ते अथवा एजय इति यः शब्दः सिद्धः अस्ति सः खिदन्तः अस्ति। कथं? खित् अन्ते अस्ति यस्य सः खिदन्तः। खित् कः? कश्चन प्रत्ययः। सः कः खित् प्रत्ययः अस्माभिः विहितः? खश् इति प्रत्ययः किल। खश् इति खित् प्रत्ययः विहितः। अतः एजय इति शब्दः कीदृशः अस्ति? खिदन्तः अस्ति। खिदन्तः अस्ति। समीचीनम्। इदानीं जन एजय इति स्थिते एजय इति खिदन्तत्वं भजते। अतः अत्र विशिष्टं किञ्चन कार्यम् अग्रे उच्यते। लक्ष्यं किम् अस्ति, किं साधनीयमस्ति? जनमेजयः। जनमेजय। अतः सूत्रमधुना अस्यां स्थितौ पठनीयमग्रे अस्ति। अरुर्द्विषदजन्तस्य मुम् इति अस्ति सूत्र। सूत्रे द्वे पदे स्तः। अरुर्द्विषदजन्तस्य इति षष्ठीविभक्तेः एकवचनान्त, मुम् इति प्रथमान्त। समीचीनं। षष्ठाध्यायस्य तत्र तृतीया तृतीयपादस्य प्रसङ्गः एषः। तत्र इतः पूर्वं विद्यमानेभ्यः सूत्रेभ्यः विद्यमानेषु सूत्रेषु खित्यनव्ययस्य, खिति अनव्ययस्य इति समग्रमपि सूत्रमनुवर्तते। अलुगुत्तरपदे इति अधिकारे एतत् पठितं भवति, ततः अलुक् इति च अनुवर्तते। अतः तत्र सूत्रार्थः द्रष्टव्यः। हा, सूत्रार्थादपि पूर्वम् अरुर्द्विषदजन्तस्य अस्य विग्रहं वदामि। अजन्तस्य इति अस्ति खलु, अजन्तस्य कथं विग्रहः? अच् अन्तः यस्य सः अजन्तः, अथवा अच् अन्ते यस्य सः अजन्तः। ततः अरुश्च, अरुस् इति शब्दः भवति अत्र। अरुश्च द्विष द्विषश्च अजन्तश्च। अरुर्द्विषदजन्तम् समाहारद्वन्द्वसमासः। तस्य अरुर्द्विषदजन्तस्य एवं तत्र षष्ठी विभक्तेः एकवचनान्तम् इदम् अवगन्तव्यं समाहारद्वन्द्वस्य। समीचीनं। सूत्रार्थमधुना पश्यामः। अरुषः नाम अरुष् अरुस् अरुष् इति यः शब्दः वस्तुतः सकारान्तः भवति, परन्तु षत्वं भवति तस्य पश्चात्। अरुषः नाम अरुष् इति शब्दस्य द्विषतः द्विषत्, हा मया द्विषस्य इति उक्तं खलु, न न न, अरुश्च द्विषश्च इति उक्तं खलु, न न न, तथा न। अरुश्च द्विषच्च, द्विषत् द्विषत्, इति दत्तं हा, द्विषच्च, द्विषत् इति दत्तं। हा, द्विषत् शब्दः अस्ति तकारान्त, द्विषत् च, हा, अत एव अत्र षष्ठी युज्यते खलु। अरुषः नाम अरुष इत्यस्य, द्विषतः नाम द्विषत् इत्यस्य, अपि च तादृशः यः कोऽपि शब्दः यः अजन्तः भवतु, अच् प्रत्याहारः भवद्भिः ज्ञायते एव। अजन्तस्य च शब्दस्य
मुमागमः भवति, परन्तु कदा भवति? यदा तस्मात् परे तादृशं किञ्चन उत्तरपदं भवेत् यत् खिदन्तं भवेत्। यथा अस्माकं सविधस्थितिः लब्धा एव अस्ति। का? जन एजय। तत्र यद्यपि अरुषः उदाहरणमग्रे आगमिष्यति, द्विषतः अपि उदाहरणमग्रे आगमिष्यति, परन्तु अकारान्तः तु अस्माकं सविधे अस्ति एव, अजन्तः तु अस्ति एव। सः कः? जन इति अस्ति। अतः जन एतस्मात् अकारान्तात् परे एजय इति खिदन्तः अस्ति एव। तादृशे खिदन्ते उत्तरपदे एजय इति पदमेव अस्ति। यद्यपि एजय इत्यस्य सुबन्तत्वं नास्ति, न च तिङन्तत्वम् अस्ति। यथा अस्माभिः तु तत्र एजिर् धातुः स्वीकृतः, ततः खश् कृतः, ततः मध्ये शप् आनीतः, ततः पररूपम् इत्यादिकं कृत्वा गुणादिकं कृत्वा आयादेशादिकं कृत्वा एजय इति साधितं। शुभप्रत्ययः तु नानीतः, तिङ्प्रत्ययोऽपि नानीतः। न च अन्यविधानि सूत्राणि यानि अस्माभिः पदसंज्ञाविधायकानि पठ्यन्ते अष्टाध्याय्याम्। सुप्त्यन्तं पदं नः केसिति च स्वादिषु सर्वनामस्थाने इति चत्वारि सूत्राणि यानि पदसंज्ञाविधायकानि सन्ति, तेषु विद्यमानेषु न केनापि सूत्रेण एजय इत्येतस्य पदसंज्ञा क्रियते। अतः उत्तरपदत्वम् एजय कथम् इति न शङ्कनीयं। किमर्थं? यतः समासे उत्तरपदव्यवहारः सुबन्ताय अथवा तिङन्ताय इति न। सुबन्ताय अथवा तिङन्ताय एव उत्तरपदव्यवहारः इति न। तर्हि समासे उत्तरपदव्यवहारः कस्मै? पदव्यवहारः नाम उत्तरपदत्वेन तत्र कः गृह्यते इति चेत् तत्र सिद्धान्तः अस्ति। समासे यः चरमावयवः भवति तद् उत्तरपदत्वेन गृह्यते। चरमः अर्थात् अन्तिमः, अवयवः नाम तस्य भागः। स- सः अन्तिमः भागः तत्र सुबन्तं वा भवतु तिङन्तं वा भवतु, अथवा सुबन्त तिङन्त भिन्नः एजय सदृशो वा भवतु, तत् उत्तरपदत्वेनैव परिगण्यते। सम्यक्। एषः सर्वोऽपि विचारः समासे कृतः भवति। समासप्रकरणं तु कौमुद्याम् इतः पूर्वं जातम् अस्ति, एतत्तु कृदन्तप्रकरणमस्ति। अतः एजय इति परतः उत्तरपदम् अस्ति। अतः तत्र जन एतस्य मुमागमः भवति, परन्तु कश्चन निषेधः उक्तः। पश्यन्तु, न तु अव्ययस्य, नाम यदि पूर्वपदं किमपि अजन्तम् अस्ति, परतः खिदन्तमपि अस्ति, परन्तु तत्पूर्वपदम् अजन्तं यद्वर्तते तत् अव्ययं न स्यात्। अरुस् इति तु अव्ययं न भवति, द्विषत् इत्यपि अव्ययं न भवति। अजन्तानि अव्ययानि लभ्यन्ते। अजन्तानि तु अव्ययानि भवन्ति। बहूनि अव्ययानि अजन्तानि तु निश्चयेन लभ्यन्ते। अतः यदा पूर्वपदमत्र अव्ययं भवति, परतः खिदन्तं किमपि भवति, तदा तत्र तादृशस्य अजन्तस्य अव्ययस्यापि मुमागमः न भवति, अनव्ययस्य इति अनुवृत्तेः अत्र लाभात्। अस्तु, तद्दलकृत्य विचारसन्दर्भे विचारयिष्यामः, द्रक्ष्यामः। ततः पूर्वं प्रकृते आगच्छन्तु। तर्हि मुमागमः यदा कृतः, मुमागमः कीदृशः अस्ति? कित् अस्ति वा, टित् अस्ति वा, मित् अस्ति वा? मित् अस्ति किल मित् अस्ति। उमागमः। तर्हि अस्ति मित् मिदचोन्त्यात् परः इति अन्त्य अवयवः पूर्वम्। परिचोन्त्यात् परः इति परिभाषया कस्य अन्तावयवः भवेत्? अन्त्याच् तदेव। पूर्वम्। न न न न, तथा न भवति। मितिचोन्त्यात् परः जन एजय इति स्थिते मुमागमः कस्य उच्यमानः अस्ति? नाम मुम इति आगमश्चेत् आगमी कः? सन्देशः कस्य अस्ति? मकारः अस्ति किल। खिदन्तः। हरि ओम्। न, अहं किं पृच्छामि, जन एजय इति स्थिते अरुर्दुषतजन्तस्य मुम् इत्यनेन कस्य मुमागमः उक्तः?
ओ एवम् अस्तु जन् इत्यस्य भवति जन अन्त्य इति जन इति हा अनन्तस्य उक्तः। हा अस्तु कः मुम् उक्तः? तर्हि मम प्रश्नः आसीत् मुम् इति यस्य उक्तः कस्य उक्तः? जन इत्यस्य यस्य भवति उक्तः किल तस्य येज् धातोः। न धातोः न उक्तः वर्तते। अतः यस्य उक्तः तस्य किम् अवयवः स्यात् सः? अन्त्य अवयवः मित् अस्ति किल हा मिदचोन्त्यावर इत्यस्य अन्त्य। तर्हि कः सः अन्त्यः? जन नकारात् परम् न परम् आगच्छति इति प्रायः नकारात् परः यः अकारः तस्मात् अनन्तरं मकारः तस्मात् परः तस्य एव अवयवः मिदचोन्त्यात् पर इत्यस्य सूत्रार्थः स्मर्येत खलु। तस्य एव अवयवः मित् स्यात् इत्युच्यते खलु। हा, तर्हि का स्थितिः जाता अधुना? जन म एजय जन इति मु एजय इति स्थितिः जाता। तदेव सत्यं अत्र पश्यन्तु शिव शित्वा छबादिः तद् अस्माभिः कृतमेव न। खश शित् अस्ति अतः तिंशिसार्वधातुकन्तेन सार्वधातुकसंज्ञा भवति अतः शबादिः नाम कर्तृशप् इत्यनेन शप् पररूपम् इत्यादिकं भवति इति भावः। अतः जनम् एजयति इति जनम् एजय मेलयामः चेत् जनमेजय इति भवति ततः तस्य सुप्रत्ययस्य ऋत्विसर्गादिकं कृत्वा जनमेजयः इति रूपं सिद्धं भवति। एवं खलु अवगतम्? हाँ विजयमहोदय कथयति अनव्ययस्य सत्यम् अनव्ययस्य एव परन्तु अत्र तत् अनव्ययं किम् इति चेत् जन इत्येव अस्ति। अकारान्तम् अनव्ययं नाम अव्ययं न इति स्पष्टम् उदाहरणम्। आं हम्म? महोदय स्पष्टं स्पष्टं अग्रे अधुना गच्छामः। अग्रे अत्र वार्तिकमेकम् अस्ति। वातशुनि तिल शर्धेषु अजधेट् तुदजहातिभ्यः खश उपसंख्यान्। वातशुनि तिलशर्धेष्वजधेट् तोदजहातिभ्यः खश उपसंख्यानम् एवं पठनीयं परन्तु मया सौकर्यार्थं विच्छित्य पठितम्। वातशुनि तिलशर्धेषु इति एकं पदं सप्तम्यन्तम्। हम्म? वातश्च शुनी च तिलश्च शर्धश्च वातशुनि तिलशर्धाः तेषु वातशुनि तिलशर्धेषु हम्म? सप्तमी सप्तमी अपि कीदृशी उपपदसप्तमी नाम उपपदसम्बद्धा सप्तमी नाम एतेषु उपपदेषु सत्सु कति सन्ति एते वात शुनि तिल शार्धा चत्वारः सन्ति एते शब्दाः। द्वितीयं पदं पश्यन्तु धेट् तुदजहातिभ्यः हम्म? धेट्पाने तुदव्यथने ओहाक् त्यागे ओहाक् इत्यस्य जहाति इति रूपं भवति। एतेभ्यः धातुभ्यः खशः नाम खश् प्रत्ययस्य उपसंख्यानं नाम वचनं करणीयम्। एजेः खश् इत्यनेन तु ण्यन्तात् एजि इति धातोः एव खश् प्रत्ययः विहितः। तर्हि वातमजाः मृगाः इत्यादीनां प्रयोगाणां का गतिः तत्रापि तत्र खश श्रूयते खलु। तर्हि तेषां सिद्धिः कथं स्यात् इति चेत् सूत्रकारस्य कार्यं किञ्चित् इतोपि स्पष्टतया बोधितवान् अथवा पूर्णतां प्रति नीतवान् वार्तिककारः। तर्हि कः अर्थः वार्तिकस्य अवगतः एव तथापि सरलतया वदामि। वात इति उपपदे सति धेटपाने इति धातोः खश् प्रत्ययः भवति। शुनि इति उपपदं यदि भवति
तदा तुद धातोः तत्र न न न न गड़बड़ जातं पुनः वदामि वात् इति उपपदे सति प्रथमः धातुः अस्ति अज धातुः कः धातुः अस्ति मया एतत् पूर्वं न उक्तः खलु अत्र आम् अज धातोः खष् प्रत्ययः भवति कस्मिन् उपपदे सति वात इति उपपदे सति ततः हम्म, शुनि इति उपपदे सति धेट् धातोः खष् प्रत्ययः भवति द्वितीयं जातं तृतीयं पश्यन्तु तिल इति उपपदे सति तुद धातोः खष् प्रत्ययः भवति इति तृतीयस्य परिगणना जाता चतुर्थम् अस्ति शर्ध शर्ध शर्द इति उपपदे सति हा धातु ओहाक् इत्यस्य हा अवशिष्यते खलु हा धातोः तत्र खष् इति प्रत्ययः भवति इति एतस्य अर्थः अत्र अवगन्तव्यः समीचीनम् अजधातुः गतिक्षेपणार्थयोः भवति वा इति एकक्षणं पश्यामः अजेर्व्यघञपोः इत्यपि श्रूयते खलु एकं सूत्रम् अर्थं विस्मरन् अस्मि पश्यामः ओहो एतत्तु सूत्रपाठः धातुपाठं पश्यामः अज इति तावान् कालः हा सम्यक् स्मृतं मया अज गतिक्षेपणय गत्यर्थकः क्षेपणार्थकः च वर्तते समीचीनम् अस्तु हा तर्हि प्रथमम् उदाहरणं साधयामः नाम प्रथमम् उपपदं स्वीकुर्मः प्रथमं वार्तिके प्रथमम् उपपदं किम् उक्तं हरिः ओम् श्रूयते वात वात इति अस्ति आ, न तर्हि यथा सङ्ख्यानियमेन प्रथमः च धातुः कः सम्बध्यते अत्र कः अस्ति धातुः वार्तिके प्रथमः वात इति भवति न धातुः वात ओ धातुः तु वात इति तु प्रथमम् उपपदम् अस्ति धातुः एतेन सत्यं सह सत्यं प्रथमः धातुः कः सम्बध्यते मया अधुना वार्तिकस्य अर्थः उक्तः खलु तत्र तु अ, अ, धातु अज् इति अस्ति न अज् धेट् न सम्बध्यते खलु सा सन्देशे प्रेषयन्ती अस्ति विजया महोदय धेट् एवं तु वा द्वितीयः धातुः अस्ति प्रथमः धातुः कः अस्ति तस्मिन् अज् अज् अस्ति न अज् अज् धेत् इति धातुः अस्ति तर्हि प्रथमे उपपदे वात् इति उपपदे सति अज धातोः कः प्रत्ययः खश् प्रत्यय अश् भवति प्रत्ययः भवति सम्यक् तर्हि वातम् अजन्ति इति विग्रहः अत्र भविष्यति वातम् अजन्ति ये मृगाः ते मृगाः वातमजा मृगाः भवन्ति हम्म? तो फिर वात इति वात अम् इति उपपदे सति अज धातोः खष् प्रत्ययः एतेन वार्तिकेन भवति का स्थितिः जाता हरि ओम् का स्थितिः जाता कोऽपि वदेत् अथवा अहम् एवं न पृच्छेयं वा किं वदन्ति पृच्छतु महोदय कार्ये अस्मिन् क्षम्यताम् वात अम् अज् खश् तस्मात् खश् भवति किल वात अम् अज् खष् हा इति जातं खलु सत्यम् खशानुबन्धलोपं कृत्वा किमवशिष्टम् अवशिष्यते सुबोधातुप्रातिपदिकः इत्यनेन सुब्लुक् कृतः का स्थितिः जाता आहत्य वात अज् वात वात अज अज् पुनः खशं सार्वधातुकं निमित्तीकृत्य कः विकरणप्रत्ययः प्राप्तः भवति मुमु भवति न मुम् आ, न न विकरणप्रत्ययः तु क्षम्यताम् वदामि महोदय कोऽपि आगतम् केऽपि अन्येपि वक्तुं शक्नुवन्ति कः विकरणप्रत्ययः भवति जन्मेजयः इत्यत्र कः विकरणप्रत्ययः कृतः
सन्देशे दृश्य है। खश् खश् विकरणप्रत्ययः नास्ति खलु। विकरणप्रत्ययः तु विकरणप्रत्ययः किमर्थम् आगच्छति तत्र महोदय? जनमेजयः इत्यत्र कथमागतः विकरणप्रत्ययः? हा, सन्देशे सा वदन्ती अस्ति विजयमहोदय, शप् इति। सम्यक्। शप् केन आगतः? कर्तरि शप्। कः अर्थः तस्य? कर्तृर्थे सार्वधातुके परे धातोः शप् भवति। अत्र कर्तृर्थकः सार्वधातुकप्रत्ययः कः, यः वार्तिकेन विहितः? खश् इति प्रत्ययः किल? किमर्थं सः सार्वधातुकः? तिंशित् सार्वधातुकम् इत्यनेन किंचित् शित्वस् सार्वधातुकमित्यनेन कस्मिन् अर्थे सः विहितः, विधीयते? कर्त्रार्थे कर्तृर्थे। विधीयते केन किल? सूत्रेण? अतः केन सूत्रेण आ, कर्ता इति अर्थः ज्ञायते? कर्तरि कृत् कृत् कर्तरि। प्रत्ययः अस्ति हाँ, अतः कर्तृर्थे सार्वधातुके परे धातोः अत्र तर्हि का स्थितिः जाता? विकरणप्रत्ययः यदा आगतः तर्हि का स्थितिः जाता? कर्तरि शप् शित् अस्ति। शपं विहाय विधाय शपः विधानं कृत्वा स्थितिः का जाता अधुना अत्र यद् उदाहरणम् अस्माभिः आरब्धमस्ति? वात अच् वात अज वात अच् भवति, अज् इति भवति किल? हाँ, अग्रिमं कार्यं किम्? अतो गुणे इत्यनेन पररूपं का स्थितिः जाता? पररूपं भवति। वात अज् अ हाँ, वात अज अ वात अजा, वात अज इति लब्धम्। इदानीं वात अज इति स्थिते खिदन्तम् उत्तरपदं किम्? अज् अस्ति न, अज् अस्ति अज इति किदन्तम्। खिदन्तम् उत्तरपदम् अजन् अस्ति। अज हम्म। खिदन्तम् उत्तरपदं लब्धं चेत् मुमागमः अधुना केन सूत्रेण? मुमागमार्थं किं सूत्रं पठितं जनमेजयः इत्यत्र? जनने जयः इत्यनेन तत्र तु अरुविषजन्तस्य अरुर्द्विषदजन्तस्य मुमागमं विधाय किं का स्थितिः जाता? वात म अज वातम इति अज मेलनेन किं वातम जातं? वाते वात् मेलनेन वातमेज किं जातं? वातमेज इति भवति अरे, न? मे कुतः आगतम् अत्र? एकारः कुतः आगतः? ओ क्षम्यतां, वात अत्र अस्ति खलु वातज उदाहरणं, वातमज इति शब्दः जातः। वातमज इति भवति, सत्यं ततः सत्यं। प्रथमविभक्तेः बहुवचनविवक्षायां जस् प्रत्यये परतः वातमजा मृगाः। वातमजाः मृगाः कोऽर्थः? यत् तादृशाः मृगाः तथा वेगेन धावन्ति यत् धावनसमये यदा ते धावन्ति तदा ते वायुमेव क्षिपन्ति इति अनुभूयते। यथा किमपि अस्माकं पुरतः बैक् यानं वा कार यानं वा विमानयानं वा रेल यानं वा वेगेन यदा गच्छति तदा तद्यानं वायुं क्षिपत् गच्छति खलु। तस्य अनुभूतिः भवति तेन अस्माकं वायोः स्पर्शः जायते। अतः तत्र कालिदासादिषु काव्येषु एतादृशः प्रयोगाः लभ्यन्ते। नाम तत्र आश्रमे तादृशाः मृगाः अथवा वने तादृशाः मृगाः यदा ते समूहे धावन्ति खलु तदा ते वायोः एकं वेगविशेषं क्षिपन्ति। अतः तादृशाः एते वातमजाः मृगाः सन्ति। अपि च मृगाः एव भवितुम् अर्हन्ति इति न। वातमजं विमानं, वातमजं वातमजा द्विचक्रिका, वातमजः अश्वः, वातमजः अजः एवमपि भवितुमर्हति। यदि अजः धावति तर्हि सोऽपि वातमजः भवितुमर्हति। अथवा वातमजः मनुजः एवमपि भवितुमर्हति। मनुजः नाम मानवः। अस्तु। हा, इदानीं द्वितीयम् उपपदं वार्तिके किम् अस्ति? हरि ओम्।
कुत्र गच्छन्ति भवन्तः पाठं त्यक्त्वा? सन्देशः आगतः, पश्यामि। न न, धातुं न पृच्छामि अहम्, उपपदं पृच्छन् अस्मि। भवती तु धेट् इति वदन्ती अस्ति तत्र। द्वितीयम् उपपदं शुनि किम् वा अस्ति? महोदय? हाँ जी। शुनि वा? शुनि। शुनि वा? शुनि इति द्वितीयम् उपपदं। द्वितीयः धातुः कः अस्ति? धेट् इति अस्ति। धेट् इति अस्ति। तर्हि शुनि इति द्वितीये उपपदे सति यथासङ्ख्यसम्बन्धः अस्ति एषः, तत्तु ज्ञायते खलु? वार्तिके उक्तानाम् उपपदानां तत्र शुनि इति नाम उक्तानाम् उपपदानां धातुभिः सह सम्बन्धः यथासङ्ख्यसम्बन्धः अस्ति इति ज्ञायते खलु? आम् आम् महोदय। केन सूत्रेण? यथासङ्ख्यम् अनुदेशसमानाम्। यथासङ्ख्यमनुदेशसमानम् इत्यनेन। समीचीनम्, उत्तमम्। तर्हि द्वितीयम् उपपदम् उक्तं भवद्भिः, दृष्टं भवद्भिः शुनि। द्वितीयः च धातुः कः? धेट धातुः। अतः अनयोः इदानीं संयोगेन शुनिन्धयः इति प्रयोगः साधनीयः। अत्र पश्यन्तु, शुनिन्धयः। समीचीनम्। तदर्थं परन्तु एकं सूत्रम् इतोपि अपेक्षितम् इत्यस्ति विषयः। अस्तु, आरम्भं कुर्मः। शुनिं धयति, शुनीं धयति, शुनिन्धयः। नाम शुनि भवति बिच, कुतिया जिसे बोलते हैं हिंदी में, इंग्लिश मध्ये प्राय बिच इति स्मरामि। शुनकस्य पत्नी अथवा शुनः पत्नी शुनि। तां धयति नाम तस्याः पानं यः करोति, स्तनपानं यः करोति, यः किमुच्यते, पपि इति उच्यते वा? शुनकशावकः अथवा शुनक बालशुनकः यः भवति, तादृशः बालशुनकः शुनिन्धयः। तर्हि तत्र शुनीं धयति इति विग्रहे तत्र शुनि अम् इति उपपदे सति धेट् धातुः स्वीकरणीयः। धेट् भवति टित्, तस्य टकारस्य इत् संज्ञा भवति। तर्हि किमवशिष्यते? शुनि धे इति अवशिष्यते। शुनि अम् धे इति अवशिष्यते। सम्यक्। कुर्वन्तु खश् प्रत्ययम्, कुर्वन्तु तस्य अनुबन्धलोपम्, आनयन्तु शपम्, कुर्वन्तु पररूपम्, धातोः च कुर्वन्तु अयादेशं। का स्थितिः जाता? एतानि सर्वाणि कार्याणि कृत्वा का स्थितिः लब्धा? हम्म? का स्थितिः लब्धा? महती प्रक्रिया तु मया एव उक्ता। इदानीं भवद्भिः तस्याः प्रक्रियायाः कथनानन्तरं स्थितिः का लब्धा अस्ति एतावत् तद् वक्तव्यम्। हम्म? एकः सन्देशः आगतः। तद् तद् भवतु, नाम एचोयवयवः तु अत्र तद् अपि कृतं, सर्वं मया उक्तमेव। अहं तु अन्ते स्थितिः का लब्धा अस्ति अधुना। सन्ति केऽपि लिखन्तः अथवा अत्र विराजन्ते केऽपि अथवा गताः म्यूट् कृत्वा? क्षम्यतां महोदय। शुनिन्धय इति स्थितिः न लब्धा अस्ति। न कुतः नीतवती भवती? शुनि इत्यस्य ईकारस्य ह्रस्वम् ईकारं कुतः कृतवती भवती? सा न लब्धा अस्ति। अतः पुनः वदामि, शृण्वन्तु। शुनिं धयति इति विग्रहे शुनि अम् धे, धेट् इत्यस्य धे अवशिष्यते इति उक्तं खलु? धे इति स्थिते ततः खश् प्रत्ययः। खशः किम् अवशिष्यते? अ अवशिष्यते। शुनि धे अ, शप् कृतः। शुनि धे अ पररूपं शुनि धे एचोयवायवः शुनि धय एतत् सर्वं मया उक्तं स्वयमेव। तर्हि इदानीम् अहं पृच्छन् अस्मि, का स्थितिः लब्धा अधुना?
तत्र मुं न भवति वा महोदय? तत्तु पश्चात् खलु, अहं मुमं यावत्तु न प्राप्तः अस्मि। शुनिधे इति भवति किल? शुनिधे अ इति भवति। शुनिधयः। शुनि धय शुनि इति स्थितिः खलु लब्धः अस्ति। हा, सुनिधया शुनिधयः इति। शुनि धय इति स्थितिः लब्धः अस्ति। तो शुनि धय इति स्थिते इदानीम् अत्र मुमागमः तु भविष्यति। खिदन्तं किम् शुनि अस्ति? शुनि धय इत्यत्र खिदन्तं किम् अस्ति? धय धे इति अस्ति न, धय इति अधुना धय अस्ति इति धय। खिदन्तं, धे इति न, धय इति खिदन्तम् अस्ति। अतः तत् मुमागमः केन सूत्रेण? अरुद्विषदजन्तस्य अरुर्दुषदजन्तस्य मुमित्रेण मुमागमः। कस्य कस्य मुमागमः? शुनि इत्यस्य अजन्तः अस्ति इति कारणात्। हाँ, शुनि इत्यस्य अजन्तत्वं भवति। हाँ, परन्तु अत्र मुम आगमः पश्चात् भविष्यति, ततः पूर्वम् अन्यत् किमपि कार्यमस्ति। तत् कार्यम् इदानीं पठनीयमस्ति। तद् वयम् अग्रिमे पाठे पठिष्यामः। शुनि इत्यत्र विद्यमानस्य ईकारस्य ह्रस्वविधानार्थं सूत्रम् अस्ति, तद् वयम् अग्रिमे पाठे पठिष्यामः। एतावता वयं कुत्र प्राप्ताः स्मः? शुनि धया। एतावत् पर्यन्तां प्रक्रियाम् अग्रिमे पाठे आदौ भवन्तः वदिष्यन्ति, ततः परम् अहम् अग्रे पाठयिष्यामि खित्यनव्ययस्य। समीचीनं? शक्यते? अस्तु अस्तु महोदय, अवश्यम्। तर्हि भवतु, मङ्गलं कुर्वन्तु। अद्यतनपाठे यदि कोऽपि प्रश्नः अस्ति तर्हि पृच्छन्तु। अस्तु, मुनित्रयं अर्थः नमस्ते। अर्थः क्षम्यता, अर्थः किम् अस्ति महोदय शुनिधयः इति? उक्तः मया, पुनः वदामि। शुनि अर्थात् हा हा, अस्तु अस्तु। शुनकपत्नी, शुनकस्य बिच्, शुनकस्य कुतिया, एतत् सर्वम् उक्तवान्। ततः अस्तु। तस्याः पानं करोति यः बालशुनकः। हा कुत्ता इति न, अस्तु। सः सन्देशे किं लिखन्ति अस्ति? कुत्ता एकक्षणं, सन्देशे किमपि लिखितवती। पप्पी पप्पी इति उक्तं भवता। किमुक्तं? पप्पी। हाँ हाँ, हाँ, सत्यं पपि पपि, सत्यं हाँ सत्यं। सत्यं। हाँ, ठीक ठीक ही बोला। तो कुत्ते का बच्चा इति। आम् हाँ, अतः शुनिं धयति यः, सः शुनिं धय इति भवति। तर्हि अस्तु। श्रौत्रार्हन्ति जणैर्पुण्यैर्महर्षिभिर्हरितिवं तोष्टूयमानोऽप्यगुणो विभ्रविजयते तराम्। पूर्वार्धे कथिताः सूर्यपञ्चमाध्यायवर्तिनः प्रत्ययात् कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्य षट्त्रिंशः पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।